येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रारन्ति शनैर्पुण्यैर्महर्षिभिरहर्दिवं प्रोक्तोऽयमानोक्तेनो निर्विजयतेतरा। वयम् इदानीं गतदिवसे वयं विभाषापरेः इति सूत्रं दृष्टवन्तः। विभाषापरेः इत्यत्र परेर्व्येञः वा सम्प्रसारणं स्यात् ल्यपि इति तत्र उक्तं। तुकं बाधित्वा परत्वात् हलः इति दीर्घः परिव्याय रूपद्वयं तत्र अभूत्। तत्र कश्चन प्रश्नः उपस्थितः। तद् एवमस्ति, कथं मुखं व्यादाय स्वपिति नेत्रे निमील्य हसति इति प्रश्नः। अर्थात् प्रश्नस्य आशयः एषः, तत्र एवमस्ति, व्यादानं तथा निमीलनम् एतयोः द्वयोः तत्र पूर्वकालिक यदा तत्र समानकर्तृकयोः इति तत्र अस्ति खलु, समानकर्तृकयोः पूर्वकाले इति सूत्रेण त्वा प्रत्ययः भवति, पूर्वकाले इति भवति। कश्चन मुखमुद्घाट्य निद्रां करोति, मुखं व्यादाय स्वपिति अथवा नेत्रे निमील्य हसति, तत्र उभयत्रापि समानकालः भवति, पूर्वकालः इति तु नास्ति। कश्चन निद्रां करोति, तस्य मुखम् उद्घाट्य सः निद्रां करोति, मुखं व्यादाय नुत्सति, तर्हि पूर्वकालक्रिया इति नास्ति, समानसमये भवति। कश्चन हसति, हसनकाले तस्य नेत्रे निमीलयति, तर्हि समानकाले भवति, पूर्वकालः इति तु नास्ति। तर्हि कथं तर्हि व्यादाय अनन्तरं निमील्य इति त्वाप्रत्ययः भवति तत्र पूर्वकाल एतद् स्वीकृत्य, कारण तत्र समानकालः खलु, पूर्वकालः इति तु नास्ति, स्वपनकाले एव व्यादानं भवति, हसनकाले एव निमीलनं भवति नेत्रयोः, तर्हि कथं भवति एषः इति एकः प्रश्नः। तत्र कथं मुखं व्यादाय स्वपिति नेत्रे निमील्य हसति इति, तर्हि तत्र उत्तरमुक्तं, व्यादान निमीलन उत्तरकालेपि स्वापहासयोरनुवृत्तेः, अर्थात् व्यादान निमीलन उत्तरकालेपि तदनन्तरमपि किं भवति, स्वापहासयोः अनुवृत्तेः तदंशविवक्षया भविष्यति इति अस्ति। यदा निद्राकाले सर्वदा एवं व्यादानं भवति इति तु नास्ति, तदनन्तरमपि निद्रा भवति, तद्वद् हसनकाले सर्वदा नेत्रे निमीलयति इति नास्ति, निमीलन उत्तरकालेपि हसः भवति, तर्हि तदर्थं तत् स्वीकृत्य तादृशविवक्षा तत्र अस्ति इति उक्तं। तदेव व्यादान निमीलन उत्तरकालेपि स्वापहासयोः तत्र अनुवृत्तेः तदंशविवक्षया भविष्यति इति उक्तं। तत्र एवं विवक्षा, कारण तदनन्तरमपि निद्रा उत्तरकालेपि मुखव्यादानानन्तरमपि तत् समाप्त्यनन्तरमपि निद्रा भवति, एवमेव हाससमये नेत्रे निमीलयति, तदनन्तरमपि
नेत्रम् उद्घाट्यापि हासः अनुवर्तते तर्हि एवं तत्र तदुत्तरकालस्य विवक्षा भवति। तदुत्तरकालेऽपि स्वापहासयोः अनुवृत्तेः तदंशविवक्षया तस्मिन् अंशे तदंशविवक्षया तत्र भविष्यति इति एक आचार्यस्य तत्र विवरणमस्ति। मुखं यदा बन्धितं भवति, मुखं पूर्ववत् भवति, तदनन्तरमपि अथवा नेत्रनिमीलनानन्तरमपि स्वापः वा हासः वा तस्य अनुवृत्तिः भवति। तम् अनुवृत्तिक्षणं स्वीकृत्य तस्मिन् अंशे पूर्वकालिकत्वं विचिन्त्य तत्र पुनः त्वाप्रत्ययः भवति इति तस्य कथनस्य आशयः। इति तावत् तस्य विवरणं दत्तमस्ति। मुखं व्यादाय स्वपिति अनन्तरं नेत्रे निमील्य हसति इति तत्र तादृश अर्थे सः प्रयोगः इति तावत्पर्यन्तं तस्य विवरणमस्ति। इदानीं वयम् अग्रे गच्छामः। तावत् एकः विषयः ह्यस्तनविषयः अवशिष्टः आसीत्। तत् कृत्वा वयम् अग्रिमसूत्रं प्रति गच्छामः। आभीक्ष्ण्ये नमुल् च। नमुल् अनन्तरं यदा त्वाप्रत्ययः तु अस्ति एव, त्वाप्रत्ययस्य प्रकरणम् अग्रे अनुवर्तते। तेन सह तस्मिन्नेव तत्र प्रकरणे नमुल् इति एकः प्रत्ययः इतोपि अग्रे विधीयते। आभीक्ष्ण्ये इति अस्ति। आभीक्ष्ण्यम् आभीक्ष्ण्ये इति अस्ति। आभीक्ष्ण्ये इत्युक्ते तत्र या क्रिया वारं वारं भवति इति आभीक्ष्णम् इत्यर्थः। आभीक्ष्ण्यं नाम पुनः पुनः भवति इति। यस्य एकस्याः क्रियायाः वारं वारं भवनम् आभीक्ष्ण्यम्। आभीक्ष्ण्यम् इत्युक्ते तस्मिन् अर्थे प्रयुज्यते। पूर्वं मया दत्तं तत्सर्वं तत्र एतस्मिन् विवरणे दत्तमस्ति। भवन्तः द्रष्टुं शक्नुवन्ति। तत्र समानकर्तृकयोः पूर्वकाल इति त्वावित्युत्तरमिदं सूत्रम् इति उक्तम्। तत्र यद्यपि वासरूपविधिना त्वासित् एतस्मिन् विषये अधिकविवरणं दत्तमस्ति। किञ्चित् विवरणं दीर्घं विवरणम् अत्र अस्ति। अहं तत् स्किप् करिष्यामि। इदानीं वयं यद् आवश्यकमस्ति अनिवार्यं तद् वयं पश्यामः। आभीक्ष्ण्ये अर्थे। आभीक्ष्ण्ये अर्थे इत्युक्ते वारं वारं या क्रिया भवति तस्मिन् अर्थे तस्य द्योतने किं भवति? नमुल् इति प्रत्ययः भवति। समानकर्ता तत्सर्वं यथा पूर्वं भवति। वयम् अत्र पश्यामः। आभीक्ष्ण्ये नमुल् च पश्यतु। तत्र त्वा इति अनुवर्तते, समानकर्तृकयोः इति अनुवर्तते, पूर्वकाले इति अनुवर्तते, कृत् इति अनुवर्तते। एतत् सर्वं पूर्वमस्ति। समानकर्तृकयोः पूर्वकाले त्वा इति सर्वम् अनुवर्तते। अर्थात् त्वा अथवा किं भवति? आभीक्ष्ण्यम् इत्युक्ते पौनःपुन्यम् इति तत्र दत्तमस्ति। समानकर्तृकयोः पूर्वकाले इति आभीक्ष्ण्यशब्दस्य अर्थः दत्तः। आभीक्ष्ण्यं नाम पौनःपुन्यम् इत्यर्थः। वारं वारं भवति इत्यर्थः। पौनःपुन्यम् इति वारं वारं भवति इत्यर्थः। प्रकृत्यर्थविशेषणम्। आभीक्ष्ण्यविशिष्टे अर्थे वर्तमानात् धातोः किं भवति? नमुल् प्रत्ययः भवति चकारात् त्वाच इति। पौनःपुन्ये द्योत्ये पूर्वविषये नमुल् स्यात् त्वाच। यदा वारं वारं भवति इति तत्र तस्मिन् अर्थे किं भवति? पूर्वविषये पूर्वार्थे तत्र किं भवति? नमुल् स्यात् अथवा त्वा प्रत्ययः। उभयतापि भवन्तः एतस्य प्रयोगं तु भवन्तः जानन्ति, श्रुतवन्तः। पश्यतु तत्र स्मारं स्मारम् इति, पायं पायं, भोजं भोजं, श्रावं श्रावम् इत्यादि प्रयोगाः नमुल् प्रत्ययान्तशब्दाः, तेषाम् उदाहरणम्। एतदेव स्मारं स्मारम् इत्यपि प्रयोगः भवति, स्मृत्वा स्मृत्वा इत्यपि भवति। अर्थात् आभीक्ष्णे अर्थे त्वा प्रत्ययः अपि भवति, नमुल् प्रत्ययः अपि भवति। स्मारं स्मारम् इत्यादि प्रयोगः बहु प्रसिद्धप्रयोगः श्रूयते। पाठं पाठम् अथवा पठित्वा पठित्वा, दर्शं दर्शम् अथवा दृष्ट्वा दृष्ट्वा,
ध्यायं ध्यायं, ध्यात्वा ध्यात्वा, खादं खादं, खादित्वा खादित्वा, कारं कारं कृत्वा कृत्वा, पाचं पाचं, पचित्वा पचित्वा इति प्रयोगाः तत्र भवन्ति। तदेव तत्र द्वित्वमपि भवति, आभीक्ष्णे अर्थे द्वित्वं भवति। तत्र वयं पश्यामः द्वित्वम् अपि तत्र अस्ति। पौनःपुन्ये द्योत्ये पूर्वविषये नमुल् स्यात् त्वाच इति सूत्रार्थः। तत्र द्वित्वं च इति उक्तम्। अर्थात् यत्र तत्र यदा नमुल् प्रत्ययः यत्र भवति तत्र नित्यवीप्सयोः इति एकं सूत्रमस्ति। नित्यवीप्सयोः इति सूत्रं स्मारयति आचार्यः। द्वित्वम् इत्यत्र द्वित्वम् इत्यनेन आचार्यः नित्यवीप्सयोः इति सूत्रं स्मारयति। तत्र नमुलन्तशब्दानां तत्र वीप्सा अर्थात यत्र पौनःपुन्यता भवति अथवा वीप्सा भवति अर्थात अनेकव्याप्तं भवति, तादृश अर्थे यदा प्रयोगः भवति तत्र किं भवति, नित्यं तत्र द्वित्वं भवति इति अस्ति। नित्य वीप्सयोः इति सूत्रं तत्र अस्ति। इदं सूत्रं नित्यवीप्सयोः इति, नित्ये च अर्थे वीप्सायां च यद् वर्तते तस्य द्वे भवतः इति काशिका। नित्यवीप्सयोः इति अस्ति। आभीक्ष्णे वीप्सायां च द्योत्ये पदस्य द्विर्वचनं स्यात् इति सूत्रार्थः। नित्यवीप्सयोः इति सूत्रस्य अर्थः एषः। तर्हि तत् एतस्य सूत्रस्य स्मारणम् अत्र कारितवान् द्वित्वम् इति शब्देन। तत्र द्वित्वमित्यनेन एतद् एतस्य सूत्रस्य स्मारणं भवति। नित्यवीप्सयोः इति सूत्रस्य स्मारणं भवति। तदा आभीक्ष्ण्यम् इत्यर्थे द्वित्वं भवति। द्वित्वस्य तात्पर्यं नाम द्विवारं तस्य उच्चारणं भवति। यदा स्मारम् इति एकशब्दस्य व्युत्पत्तिः भवति, तदनन्तरं तस्यैव द्विवारं प्रयोगः भवति। स्मारं स्मारम् इति प्रयोगः भवति। तदेव द्वित्वम् इति। तत्र एवमस्ति। एतद् द्वित्वं तिङन्तशब्देषु अपि भवति, कुत्रचित् अव्ययशब्देषु अपि भवति, कृदन्तशब्देषु अपि भवति। तर्हि तत्र एकम् उदाहरणं तत्र दत्तमस्ति, तद्वयं पश्यामः। स्मारं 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 नमति शिवम् इति उदाहरणं। स्मारं स्मारम् इति पौनःपुन्येन स्मरणं भवति इत्यर्थः। पौनःपुन्येन शिवं स्मृत्वा नमति इत्यर्थः। शिवं स्मारं स्मारं नमति अर्थात् स्मृत्वा स्मृत्वा नमति इत्यर्थः। शिवं स्मृत्वा स्मृत्वा नमति इत्यर्थः। तर्हि तत्र कथमस्ति, स्मरति इति क्रियापदमस्ति खलु। स्मृधातु चिन्तायां। स्मृधातोः कः अर्थः, स्मृधातु चिन्तायाम् इति अस्ति। स्मृचिन्तायां स्मृधातु चिन्तायां। तस्माद् अनेन सूत्रेण तत्र उत्तरकालिकक्रिया अस्ति नमति। स्मृत् पूर्वकालिकक्रिया, उत्तरकालिकक्रिया नमति। तर्हि पूर्वकालिकधातु, तस्माद् आभीक्ष्णे नमुल् च इति सूत्रेण तत्र नमुल् नमुल् इति प्रत्ययः, एवं प्रत्ययः भवति। नमुल् इति प्रत्ययः भवति। तत्र नमुल् प्रत्ययः प्रथमवारम् आगतम् इति पूर्णं लिखितवान्। नमुल् प्रत्यये नकारस्य लोपः भवति, अनन्तरं लकारस्य लोपः भवति, उकारस्य उच्चारणार्थः तत्रापि लोपः भवति। तर्हि अवशिष्यते किम्, अम् इति अवशिष्यते। नमुल् इत्यत्र अनुबन्धलोपे अम् इति अवशिष्यते। स्मृ अम् इति भवति। अचोञिणिति इति सूत्रं वयं जानीमः। अत्र नित् अस्ति। अचोञिणिति इति सूत्रं वयं जानीमः। तेन वृद्धिः भवति। वृद्धिः भवति चेत् किं भवति, स्मा इति भवति, ऋ इति भवति। स्मार् अम् इति भवति। स्मार् अम् इति स्थिते तत्र मिलित्वा
स्मारम् इति भवति। सुप्रत्ययः अव्ययमस्ति, अव्ययमस्ति इति कृत्वा तस्य लोपः भवति, स्मारम् इति भवति। तत्र नित्यवीप्सयोः इति सूत्रेण तदनन्तरं स्मारं तस्य विभक्तिकार्यं भवति। विभक्तिकार्यं भूत्वा नित्यवीप्सयोः इति सूत्रेण तत्र एतस्य द्विर्वचनं भवति, द्वित्वं भवति। द्वित्वं भवति चेत् तत्र एवं रूपं भवति, स्मारं स्मारम् इति भवति। द्वित्वं भवति चेत् स्मारं स्मारम् इति रूपं भवति। इति एकम् अस्ति। यदि नमुल् भवति चेत् एवं भवति। यदि नमुल् नास्ति, तस्मिन् स्थाने त्वा भवति, तर्हि स्मृत्वा स्मृत्वा इति रूपं भवति। स्मृत्वा स्मृत्वा इति रूपं भवति। तर्हि एवमेव एवम् अपरम् अस्ति, पश्यतु। तत्र अन्यत् उदाहरणं पश्यतु। स्मृत्वा पायं पायम् इति उदाहरणमस्ति। पायं पायं गच्छति, पायं पायं गच्छति इति चिन्तयतु। एकं क्रियापदं योजनीयं भवति अस्माभिः। पायं पायं गच्छति इत्युक्ते पीत्वा पीत्वा चलति इत्यर्थः, पीत्वा पीत्वा गच्छति इत्यर्थः। पा पाने इति धातुः अस्ति, तत्रापि एवमस्ति। एकवारं प्रक्रियां पश्यामः, किञ्चित् विशिष्टमस्ति। पा धातु नमुल्, नमुल् इति अहं न करोमि इदानीम् अम् इत्येव करोमि। नमुल् इत्युक्ते अम् भवति, पा अम् भवति। आतो युक् चिण् कृतोः इति सूत्रमस्ति। आतो युक् चिण् कृतोः इति सूत्रेण तत्र स्मरन्ति भवन्तः, आतो युक् चिण् कृतोः इति सूत्रम् अस्माभिः दृष्टमासीत् पूर्वं। तत्र एवं भवति, युक् आगमः भवति। युक् आगमः भवति चेत् तत्र य इति भवति। युक् आगमे अनुबन्धलोपे य इति भवति। आतो युक् चिण् कृतोः इति भवति। तदनन्तरम् अम् इति भवति। तर्हि मिलित्वा किं भवति, पायम् इति भवति। द्वित्वं भवति चेत् तत्र पायं पायम् इति भवति। पायं पायम् इति रूपं भवति। तत्र पूर्वमकारस्य अनुस्वारः भवति, अनुस्वारस्य परसवर्णः भवति चेत् पायं पायम् इति सन्धि कर्तुं शक्यते। पायं पायम् इति तत्र सन्धि भवति, अनुस्वारः परसवर्णः, पायं पायम् इति कर्तुं शक्यते। भोजं भोजं, भोजं भोजं गच्छति, भुक्त्वा भुक्त्वा गच्छति इत्यर्थः। भुक्त्वा भुक्त्वा गच्छति इत्यर्थः। तत्रापि एवमेवं भवति। तत्र भुज धातुः अस्ति, भुज धातुः अस्ति, भुज धातोः एवमेवं भवति। विशेषतया तत्र वक्तव्यं किमपि नास्ति। भुज अस्ति, भुज धातोः नमुल्, नमुल् भवति चेत् भुज अम्। तत्र पुगन्धलघुपथस्य इति सूत्रेण गुणः भवति, तर्हि भोज इति भवति, अम् इति भवति, मिलित्वा भोजम् इति भवति। द्वित्वं भोजम् भोजं भोजम् इति भवति, मिलित्वा इति। तत्र एवमेव अन्यरूपाणि अपि द्रष्टव्यानि। श्रावं श्रावम् अस्ति, श्रुधातु, श्रुधातोः श्रावम् इति रूपं भवति। श्रुधातोः श्रावम् इति रूपं भवति। श्रु तत्र नमुल्, तत्र ञिणि अचो ञिणिति, तदनन्तरं पुनः वृद्धि श्रा इति भवति, अवादेशः यद् श्रौ इति भवति। अन्यत् सर्वं श्रुधातुः अस्ति, श्रुधातोः वृद्धिः भवति चेत् श्रौ इति भवति, आवादेशः भवति, तर्हि श्राव इति भवति। उ भवति चेत् औ भवति। रैट्, श्रावं श्रावम् इति भवति। तत्र इतोपि किञ्चित् आचार्यः किञ्चित् स्मारयति अपरविषयान्। अत्र एतावदुक्तं, श्रावं श्रावम् इति उक्तं। तदनन्तरं चिन्नमुलोः इति नमुल् परे नौ वा दीर्घः इति एकम् आनुषङ्गिकं सूत्रम् अत्र आचार्यः स्मारयति। तत्र अस्माभिः तत्र पश्यामः वयम्। एतत् सूत्रं पश्यामः। पश्यतु, चिन्नमुलोर्दीर्घो अन्यतरस्याम् इति सूत्रम्। चिन्नमुलो दीर्घो अन्यतरस्याम् इति सूत्रस्य कः अर्थः? चिन्न अनन्तरं नमुल् परगण्णि प्रत्यये परे मित्संज्ञकधातूनां किं भवति? उपधायाः विकल्पेन दीर्घः भवति।
इति उक्तम्। तत्र किं पुनरपि एकवारं पश्यतु। चिण् परे नमुल् परे च नौ परतः मितां मकार इत् भवति तादृशधातवः मिताम् अङ्गानाम् उपधायाः दीर्घो भवति अन्यतरस्याम्। तत्र एवं नियमः अस्ति। तत्र एवमस्ति निच् परे भवति चेत् तत्र पश्यामः वयं कथं भवति इति पश्यामः। तत्र उदाहरणं गामं गामम् अथवा गमं गमम् इति गम धातोः विषयः। गमं गमम् इत्यपि रूपमस्ति, गामं गामम् इत्यपि रूपमस्ति। उदाहरणं तदेव दत्तमस्ति, पश्यतु। गामं गामम् इत्यपि अस्ति, अनन्तरं गमं गमम् इत्यपि अस्ति। तत्र कथं भवति इति पश्यामः। गम धातु गम्लगतौ इति धातुः अस्ति। तत्र गम्लगतौ इति धातोः गम इति अवशिष्यते। एकवारं पश्यामः। गम इति अस्ति। गम इति स्थिते तत्र अन्यक्रियाकल्पनां कृत्वा हेतुमति च इति सूत्रेण निच् भवति। हेतुमति च इति सूत्रेण निच् भवति। गम इ इति भवति। अतः उपधायाः इति सूत्रेण तत्र उपधायाः दीर्घः भवति, वृद्धिः भवति। तर्हि तत्र गा म इ इति भवति। गाम इति भवति। मितां ह्रस्वः इति सूत्रेण पुनः तस्य ह्रस्वः भवति। तर्हि मितां ह्रस्वः इति सूत्रमस्ति, गम इ इति भवति। तदनन्तरम् आभीक्ष्णे नमुल् च इति सूत्रेण एतस्मात् किं भवति? नमुल् भवति। नमुल् भवति चेत् अम् इति भवति। गम इ नमुल् इति भवति। तर्हि गम नमुल् इत्युक्ते एवं वयं सरलरूपेण एवं लिखामः, गमि अम् इति लिखामः। इदानीं नमुल् परक इ अस्ति अत्र, अर्थात् इ तस्य परे नमुल् अस्ति। एवमस्ति खलु? अत्र इ निच् अस्ति, तस्य परे अम् अस्ति। तर्हि नमुल् परक इ अत्र अस्ति, णि अस्ति अत्र। नमुल् परक णि अस्ति इति कृत्वा तत्र अनेन सूत्रेण अकारस्य दीर्घः भवति विकल्पेन। चिन्नमुलोर् दीर्घो अन्यतरस्याम् इति विकल्पेन दीर्घः भवति। विकल्पेन दीर्घः भवति चेत् गामि अम् इति भवति। नेरनिटि इति सूत्रेण इकारस्य लोपः भवति। तर्हि गाम् अम् इति भवति। मिलित्वा गामम् इति भवति। द्वित्वं भवति, नित्यवीप्सयोः इति। तर्हि गामं गामम् इति रूपं भवति अत्र। गामं गामम्। गामं गामम् इति पूर्वमकारस्य तत्र किं भवति? अनुस्वारयै परसवर्णः इत्यादिकं भूत्वा गामं गामम् इति भवति। इति एकं रूपं तत्र प्राप्तमस्ति। चिन्नमुलोः इति सूत्रे, चिन्नमुलोः इति सूत्रं तु तत्र एवं भवति। चिन्नमुलोः इति सूत्रं वैकल्पिकमस्ति। वैकल्पिकमस्ति इति कृत्वा तत्र किं भवति? विकल्पेन दीर्घः इति अस्ति। तत्र दीर्घः यदि न भवति तर्हि गमं गमम् इति रूपं भवति। अत्र यदि दीर्घः न भवति, गमि अम् गम अम् गमम्, गमं गमम् इति रूपं भवति। कारणं तत्र दीर्घः गा इति दीर्घः वैकल्पिकः। अयं वैकल्पिकः दीर्घः। तेन कारणेन तत्र यदि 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 तत्र दीर्घः न भवति तर्हि तत्र किं भवति? गमं गमम् इति रूपं भवति। इति तत्र द्विधा रूपाणि भवन्ति इति। गमं गमम् अनन्तरं गामं गामम् इति रूपद्वयं तत्र भवति।
इति एकः विषयः तत्र चर्चितः। तदनन्तरं वयम् अग्रे गच्छामः। इदानीम् आचार्यः अपरम् एकं सूत्रमपि अत्र स्मारयति अस्मान्। किमस्ति? विभाषा चिन्नमुलोः इति नुम् विकल्पेन नुमागमविषयः। विभाषा तत्र किं भवति? यदा यदा विभाषा चिन्नमुलोः इति नुम् आगमः विकल्पेन भवति इति तत्र आचार्यः अस्मान् स्मारयति। आनुषङ्गिकं सूत्रं तत्र स्मारणमस्ति। सूत्रं दर्शयामि। एतत् सूत्रं विभाषा चिन्नमुलोः इति सूत्रम्। विभाषा चिन्नमुलोः इति सूत्रं किमस्ति? लभधातोः विषयः, विशेषनियमः लभधातोः विषये। लभधातोः चिन् प्रत्यये परे नमुल् प्रत्यये परे विकल्पेन नुमागमः भवति इति उक्तम्। लभधातोः चिन् प्रत्यये परे अथवा नमुल् प्रत्यये परे विकल्पेन नुमागमः भवति इति अस्ति। अत्र किमस्ति? उदाहरणं पश्यतु। लम्भं लम्भम् इति अस्ति, लाभं लाभम् इति अपि अस्ति। तत्र एवमस्ति। कथं भवति इति पश्यामः। तत्र कथं? लभधातुः अस्ति। लभधातुः डुलभश् प्राप्तौ इति मूलधातुः अस्ति। डुलभशौ डुलभश प्राप्तौ इति अस्ति। प्रक्रिया दृष्ट्या तु लभ इत्येव अवशिष्यते। तत्र पूर्वक्रियायाः कल्पनां कृत्वा नमुल् नमुल् भवति। लभ अम् इति स्थिते विभाषा चिन्नमुलोः इति सूत्रेण विकल्पेन नुमागमः मित्तस्ति इति कृत्वा मध्ये भवति। तदनन्तरं भ भवति। अम इति भवति। नकारस्य तत्र किं भवति? अनुस्वारः भवति। अनुस्वारस्य परसवर्णः भवति। अनुस्वारस्य परसवर्णः भवति चेत् ल म भ इति लम्भ इति भवति। अम्म इति भवति। इत्युक्ते मिलित्वा किं भवति? लम्भम् इति भवति। द्वित्वं भवति। द्वित्वं भवति चेत् लम्भम् इति भवति। लम्भं लम्भम् इति प्रथममकारस्य अनुस्वारे परसवर्णे लम्भं लम्भम् इत्यपि तत्र लम्भं लम्भम् इति सन्ति। इति एकः विषयः। नुमागमः अत्र अस्ति। नुमागमः कीदृशः नुमागमः अस्ति? अत्र वैकल्पिकः नुमागमः अस्ति। वैकल्पिकः नुमागमः। यदि नुमागमः न भवति तर्हि किं भवति? नुमागमः न भवति चेत् लभ अम अद उपधायाः इति तत्र वृद्धि उपधा लाभ अम लाभम् इति भवति। लाभं लाभम् इति भवति। लाभं लाभम् इति प्रयोगः भवति। इति द्विधा तत्र प्रयोगः भवति। तर्हि लाभं लाभम् इति अपि प्रयोगः अस्ति। लम्भं लम्भम् इत्यपि प्रयोगः अस्ति। लब्ध्वा लब्ध्वा इत्यपि प्रयोगः अस्ति। सर्वत्र त्वा तु भवत्येव। लब्ध्वा लब्ध्वा इति भवति। तत्र एवमस्ति। इयं विभाषा व्यवस्थितविभाषा अस्ति। वयं जानीमः व्यवस्थितविभाषा इति कुत्रचित् नित्यं भवति, कुत्रचित् नित्यं न भवति इति अस्ति। तदेव व्यवस्थितविभाषया उपसृष्टस्य नित्यं नु। पश्यतु, यदि उपसर्गरहितधातुः अस्ति लभ तत्र विकल्पेन भवति। यदि उपसर्गसहितलभधातुः अस्ति तत्र नुम् नित्यं भवति। तत्र विकल्पः नास्ति। तस्मादेव पश्यतु, प्रा उपसर्गपूर्वकलभधातुः अस्ति चेत् प्रलम्भं प्रलम्भम् इति भवति। तत्र नित्यं भवति। तत्र वैकल्पिकं नास्ति। इयं विभाषा व्यवस्थितविभाषा, अर्थात् कुत्रचित् नित्यं भवति, कुत्रचित् अनित्यं भवति। निश्चितमस्ति तत् कुत्र भवति इति। प्रलम्भम् इति प्र उपसृष्टस्य नित्यं नु इति उक्तम्। उपसृष्टस्य इत्युक्ते उपसर्गसहितस्य लभधातोः इत्यर्थः। उपसृष्टस्य
उपसृष्टस्य नाम उपसर्गसहितस्य। उपसर्गसहितस्य लभधातोः नित्यं नुमागमः भवति। तर्हि तत्र किं भवति पश्यतु, प्रलम्भं प्रलम्भम् इति अस्ति। तत्र तत्र प्रलाभं प्रलाभम् इति रूपं नास्ति, एकमेव रूपं भवति, नित्यं नुमागमः। कारणं तत्र प्र इति उपसर्गसहितः अस्ति धातुः। तावदस्ति। तदनन्तरं पुनः अग्रे गच्छामः। आचार्यः इतोपि एकम् आनुषङ्गिकं सूत्रं तत्र स्मारयति। इदं सूत्रं पश्यतु, जाग्रो अविचिन्नल् ङित्सु। जाग्रो विचिन्नल् ङित्सु, जाग्रो विचिन्नल् ङित्सु। तत्र किमस्ति, जाग्र इति धातु। जाग्रतेः गुणः स्यात् चिन् निल् इत्यादि सर्व नल्ङ्यद्भ्यो अन्यस्मिन् वृद्धिविषये प्रतिषेधविषये च। यत्र पश्यतु, जाग्र इत्येतस्य अङ्गस्य गुणः भवति अविचिन्नल् ङित्सु परतः। लिप् लकारः इत् भवति, तादृशं प्रत्यये परे इति भवति। तत्र अङ्गस्य गुणः भवति इति उक्तम्। अविचिन्नल् ङित्सु इति अस्ति। एतत् सर्वं तत्र अस्ति, सार्वधातुकार्थधातुकयोः इति अस्ति। तत्र अस्माकम् अत्र द्रष्टव्यमस्ति, लित् अस्ति तत्र, लित् लकारः इत् भवति तत्र प्रत्ययस्य। तर्हि तादृशविषयः अत्र अस्ति। जागृ इति अस्ति, नमुल् भवति चेत् लित् अस्ति। जागृधातु भवति, जाग्रधातु। जागृनिद्राक्षये इति धातु अस्ति, जागृनिद्राक्षये इति धातु। जागृनिद्राक्षये इति धातोः नमुल् अम्, तर्हि जागृ अम् इति भवति। तत्र किं भवति, अनुबन्धलोपः। तत्र जागृ अम्, जाग्रो अविचिन्नल् ङित्सु इति सूत्रेण तत्र ऋकारस्य गुणः, ऋकारस्य गुणः भवति चेत् जाग ऋ अम् इति भवति। जागर अम् मिलित्वा जागरम् इति भवति। जागरं जागरम् इति रूपं भवति। तत्र नित्यवीप्सयोः इति तत्र तत्र द्वित्वं। तर्हि किं भवति, जागरं जागरम् इति रूपं भवति तत्र। एवं यदा जागरं जागरम् इति एवं भवति। ण्यन्त्यस्यापि एवं भवति इति उक्तम्। अर्थात् यत्र निचन्तशब्दानामपि एवमेव भवति इति तत्र उक्तं। निचन्तशब्दानामपि एवमेवं भवति। पश्यतु, ण्यन्तस्यापि एवमेवं रूपं भवति। ण्यन्तस्य इत्युक्ते तत्र हेतुमान् निच् इति निचन्तशब्दः भवति, तस्यापि एवं ऋकारस्य गुणः भवति, निच् भवति, तस्य इकारस्य नेरण्डीति लोपः भवति। एवमेवं जागरं जागरम् इत्येव रूपं भवति इति उक्तं। तदेव ण्यन्तस्यापि एवमेवम् इत्युक्ते हेतुमति च, हेतुमान् निच्, तत्र निच् प्रत्ययः भवति चेदपि एवमेवं रूपं भवति इति तद्दर्शितम्। तावदेव तस्य किञ्चित् दीर्घं विवरणं, तस्य सूत्रस्य विवरणं तावदेव अस्ति। अग्रिमं सूत्रमस्ति न यदि अनाकाङ्क्षे इति अग्रिमं सूत्रम्। आकाङ्क्षति इति आकाङ्क्षः, आकाङ्क्षति इति आकाङ्क्षः, पचाद्यच् अच् प्रत्ययान्तः शब्दः। न आकाङ्क्षः अनाकाङ्क्षः, तस्मिन् अनाकाङ्क्षे इति अस्ति। आकाङ्क्षति इति आकाङ्क्षः, पचाद्यच्च न आकाङ्क्षे अनाकाङ्क्षः, तस्मिन् इति अनाकाङ्क्षे। न इति अव्ययम्, यदि इति सप्तम्यन्तम्, अनाकाङ्क्षे इति सप्तम्यन्तम्। यत् न यद्यनाकाङ्क्षेति आभीक्ष्णे त्वा नमुल् च समानकर्तृकयोः पूर्वकाले एतत् सर्वम् अत्र अनुवर्तते।
तत्र एवमस्ति, अत्र किञ्चित् निषेधः क्रियते, निषेधसूत्रमस्ति। त्वा अनन्तरं नमुल् इत्यनयोः निषेधः क्रियते। तत्र यच्छब्दः उपपदे पूर्वकाले, यदि पूर्वकालविवक्षा अस्ति, अनन्तरं तत्र उपपदरूपेण यत् शब्दः यदि अस्ति, तर्हि यत् प्राप्तं तन्न, तर्हि तत्र पूर्वकालार्थे यत् प्राप्नोति तन्न। पूर्वकालार्थे किं प्राप्नोति? पूर्वकालार्थे तत्र त्वा प्रत्ययः नमुल् प्रत्ययः तदेव प्राप्नोति खलु। यत् शब्दे उपपदे पूर्वकालार्थे यत् प्राप्तं तन्न, यत्र पूर्वोत्तरे क्रिये तद्वाक्यम् अपरं न आकाङ्क्षति चेत्, तत्र एवं नियमः अस्ति, पूर्वक्रिया अनन्तरम् उत्तरक्रिया, क्रियाद्वयं तु भवत्येव त्वा इत्यादि प्रयोगे। पूर्वक्रियायाः अनन्तरम् उत्तरक्रियायाः च अन्यस्य वाक्यस्य आकाङ्क्षा न भवति चेत् इत्यर्थः, न आकाङ्क्षति चेत्। यत्र पूर्वोत्तरे क्रिये, पूर्वपदस्य क्रिया पूर्ववाक्यम् उत्तरवाक्यं च पूर्वोत्तरे क्रिये तद्वाक्यम् अपरं न आकाङ्क्षति चेत्, अपरस्य वाक्यस्य परस्पर आकाङ्क्षा नास्ति चेत् इत्यर्थः। इत्युक्ते तद् वस्तुतः विवरणापेक्षया उदाहरणेन तद् तद् सरलतया वक्तुं शक्यते। उदाहरणं पश्यतु तत्र, तदनन्तरं वयं पुनः आगच्छामः। यदयं भुङ्क्ते ततः पठति इति वाक्यं। यत् अयं भुङ्क्ते ततः पठति, अत्र पश्यतु, अत्र क्रियापदद्वयमस्ति। प्रथमं भोजनं करोति, तदनन्तरं पठति। यः खादनं करोति तदनन्तरं पठति इत्यर्थः। अत्र यत् इति उपपदमस्ति। यत् अयं भुङ्क्ते ततः पठति, तत्र यत् इति उपपदम्, अनन्तरं यत् इति प्रयोगेण तत्र एक क्रियापदं तु भवति। तत्र क्रियाद्वयं, क्रियाद्वयोः कारणं तत्र वाक्यद्वयं। तत्र यतः इति अस्ति चेत्, तत्र यतः इति प्रयोगः भवति चेत् तत्र स्वाभाविकं तत्र ततः इति प्रयोगः भवत्येव। यतः इति भवति तर्हि ततः इति भवति आकाङ्क्षा, तर्हि परस्परं वाक्ययोः आकाङ्क्षा नास्ति। यत् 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 अयं भुङ्क्ते ततः पठति इति अस्ति। यदयं भुङ्क्ते इत्यत्र अपरस्य वाक्यस्य आकाङ्क्षा नास्ति। यदयं भुङ्क्ते योग्यं, तत्र तत्र तस्य विषयः समाप्तः। अपरस्य वाक्यस्य आकाङ्क्षा तत्र न भवति। तद् भिन्नं वाक्यं, ततः पठति इति भिन्नं वाक्यं। तत्र परस्पर आकाङ्क्षा तत्र नास्ति, अनाकाङ्क्षितमस्ति वाक्यद्वये। यत्र यत् इति प्रयोगेण तद् भवति। यत् इति शब्दः उपपदं भवति, अनन्तरं क्रियाद्वयस्यापि तत्र वाक्यद्वयं। तस्मात् तत्र किं भवति? ततः पठति इति भवति। ततः इति प्रयोगेण तत्र द्वयोः वाक्ययोः अनाकाङ्क्षां द्योतयति, परस्पर आकाङ्क्षा नास्ति। अतः पूर्वकालिकक्रिया अस्ति भुज धातु। भुज धातोः किं न भवति? त्वा प्रत्ययः वा भवतु, नमुल् प्रत्ययः वा भवितुमर्हति पूर्वक्रिया अस्ति इति कृत्वा। कारणं प्रथमं भोजनं करोति तदनन्तरं पठति इति अस्ति, परन्तु अत्र वाक्यस्य स्ट्रक्चर् किञ्चित् भिन्नम् अस्ति इति कृत्वा तत्र किं भवति? परस्पर आकाङ्क्षा यत्र भवति तत्रैव भवति एतत् सर्वं। त्वा प्रत्ययः नमुल् वा भवति, अत्र परस्पर आकाङ्क्षा नास्ति इति कृत्वा न यद्यनाकाङ्क्षे इति सूत्रेण तत्र एतयोः निषेधः भवति, त्वा प्रत्ययस्य नमुल् प्रत्ययस्य च। तस्मादेव भुज धातोः त्वा वा नमुल् वा न भवति, भुङ्क्ते इत्येव तत्र रूपं भवति। यदयं भुङ्क्ते ततः पठति इति भवति। कारणं तत्र आकाङ्क्षा नास्ति। यत्र आकाङ्क्षा भवति तत्र तु भिन्नं भवति। यदयं भुक्त्वा व्रजति ततः अधीते इति तत्र प्रत्युदाहरणं दत्तमस्ति। पश्यतु, इह त्वाणमुलौ न, अनाकाङ्क्षे किम् इति प्रश्नः। अनाकाङ्क्षे यत्र आकाङ्क्षा, अनाकाङ्क्षे यदि यत्र आकाङ्क्षा भवति तत्र तु एवं न भवति। तत्र तु किं भवति? तत्र तु त्वा प्रत्ययः भवत्येव, तत्र तु त्वा प्रत्ययः भवत्येव।
तस्य उदाहरणमपि प्रत्युदाहरणमपि दर्शितमस्ति तत्र। यदयं भुक्त्वा व्रजति ततो अधीते। तत्र किमस्ति? प्रथमं किमस्ति? यः कोऽपि किमपि खादति तदनन्तरं सः पठति। तत्र वाक्ये भुक्त्वा इति अस्ति, तस्य आकांक्षा अस्ति। तस्मात् तत्र पश्यतु कथं, यदयं भुक्त्वा व्रजति ततः अधीते। भुक्त्वा व्रजति इत्यत्र व्रजति इत्यनेन अनन्तरं भुज, एतयोः परस्परम् आकांक्षा अस्ति। तस्मात् तत्र किं भवति? तत्र त्वा प्रत्ययः भवति। यत्र आकांक्षा नास्ति तत्र तु त्वा प्रत्ययः न भवति इति तस्य आशयः। तस्य यत् इति तस्य उपपदमपि अस्ति। यत् अयं भुङ्क्ते, तत्र एकं वाक्यं समाप्तं, तत्र आकांक्षा समाप्ता। तस्मात् तत्र भुज धातोः त्वा प्रत्ययः वा नमुल् प्रत्ययः वा न भवति। यदयं भुङ्क्ते ततः पठति इति अस्ति। अपरवाक्ये तथा नास्ति। अपरवाक्ये पश्यतु, यदयं भुङ्क्त्वा व्रजति इति अस्ति, कारणं तत्र आकांक्षा अस्ति। अनन्तरं ततः अधीते, तत्र आकांक्षा नास्ति, ततः अधीते। तस्मात् पश्यतु, यदयं भुक्त्वा, पुनः व्रज धातोः न भवति, व्रज धातोः त्वा प्रत्ययः न भवति, व्रज धातोः न भवति इति कृत्वा तत्र व्रजति इत्येव भवति। ततः अधीते इति भवति, कारणं व्रजति इति पर्यन्तं तत्र आगत्य आकांक्षा समाप्ता। तत्र यदयं भुक्त्वा व्रजति इति तत्र स्थितं। ततः अधीते इति अपरं द्वितीयं वाक्यं, तत्र परस्पर आकांक्षा नास्ति इति कृत्वा ततः व्रज धातोः पुनः त्वाक् प्रत्ययः वा नमुल् प्रत्ययः वा न भवति इति अर्थः तत्र। एतावदेव, तत्र एक सामान्यं विवरणम् एतत्, तावदेव तत्र द्रष्टव्यमस्ति। वयम् अग्रे गच्छामः। विभाषा अग्रे प्रथमपूर्वेषु इति सूत्रम्। विभाषा अग्रे प्रथमपूर्वेषु इति सूत्रमस्ति। अग्रेश्च प्रथमश्च पूर्वश्च तेषाम् इतरेतरयोगद्वन्द्वः अग्रे प्रथमपूर्वाः इति। अग्रे प्रथमपूर्वाः इति पदत्रयम्। अग्रेश्च प्रथमश्च पूर्वश्च। अग्रे प्रथमपूर्वेषु इति सप्तमी, विभाषा इति प्रथमान्तम्। पश्यतु, तत्रापि एतत् सर्वम् अनुवर्तते। क्त्वा नमुल् इत्यादि इत्यादि सर्वं समानकर्तृकयोः पूर्वकाले इत्यादिकं सर्वं यथा पूर्वं भवति। तत्र एवमस्ति, अग्रे आभीक्ष्णे इति न अनुवर्तते। अत्र पौनःपुन्येन इति अर्थः न, आभीक्ष्णे इति न अनुवर्तते इति सिद्धान्तकौमुद्याम् उक्तमस्ति। आभीक्ष्णे इति न अनुवर्तते। येषु उपपदेषु, केषु उपपदेषु? अग्रे, प्रथम, अनन्तरं पूर्व इति शब्दत्रयम्। अग्रे, प्रथम, अनन्तरं पूर्व इति शब्दत्रये उपपदे समानकर्तृकयोः तत्र किं भवति? समानकर्तृकयोः पूर्वकाले त्वा नमुलौ विकल्पेन भवति इति उक्तम्। येषु उपपदेषु समानकर्तृकयोः पूर्वकाले तत्र त्वा नमुलौ वास्तः विकल्पेन भवति। इत्युक्ते अग्रे अग्रे भोजं व्रजति इत्यपि प्रयोगः अत्र किं नास्ति, आभीक्ष्णे अर्थः नास्ति। आभीक्ष्णे अर्थः नास्ति इति कृत्वा द्वित्वं नास्ति, केवलम् अग्रे भोजं व्रजति अथवा अग्रे भुक्त्वा इति प्रयोगः। अग्रे भोजम् अथवा अग्रे भुक्त्वा व्रजति इत्यर्थः। तत्र अग्रे भोजं व्रजति, अग्रे भुक्त्वा इत्यपि अस्ति, वैकल्पिकमस्ति। तत्र प्रथमं भोजं प्रथमं भुक्त्वा, पूर्वं भोजं पूर्वं भुक्त्वा
इत्यादि प्रयोगाः तत्र भवन्ति। तत्र विकल्पेन नमुल् भवति चेत् भुज अम् इति भोज अम् तद्वयं दृष्टवन्तः रूपं, तेन कारणेन इदानीं प्रक्रियादर्शनस्य आवश्यकता नास्ति। पूर्वं भुक्त्वा, अन्यथा त्वा भवति चेत् पूर्वं भुक्त्वा व्रजति इति भवति। पक्षे अर्थात् यदि वैकल्पिकमस्ति खलु, वैकल्पिकमस्ति अर्थात् त्वा भवितुमर्हति, नमुल् भवितुमर्हति। यदि नास्ति तर्हि किं भवति? पक्षे पक्षे लडादयः, पक्षे लडादयः इति भवति। अग्रे भुङ्क्ते ततो व्रजति इति भवति। यदि त्वा प्रत्ययः न भवति इति चिन्तयतु, कथं भवति? अग्रे भुङ्क्ते अनन्तरं व्रजति, ततः व्रजति इति अर्थः भवति। अग्रे भुङ्क्ते इति प्रथमं भोजनं करोति इत्यर्थः। अग्रे प्रथमं पूर्वम् इति समानार्थे एव अस्ति। प्रथमं भुङ्क्ते ततः व्रजति, अथवा पूर्वं भुङ्क्ते ततः व्रजति इति प्रयोगाः भवन्ति। तथा उभयदापि प्रयोगः अस्ति। अग्रे भुक्त्वा व्रजति इत्यपि प्रयोगः अस्ति, अग्रे भुङ्क्ते ततः व्रजति इत्यपि प्रयोगः भवति। तर्हि आभीक्ष्ण्यार्थं भवति चेत् कथं भवति? पौनःपुन्येन पूर्वविप्रतिषेधेन नित्यमेव विधिः भवति। तत्र नित्यमेव भवति, तत्र तु वैकल्पिकं नास्ति। यदा आभीक्ष्ण्यार्थः भवति तर्हि तत्र तु पूर्वविप्रतिषेधः भवति। तत्र पूर्वविप्रतिषेधः भूत्वा तत्र नित्यवीप्सा भवति। तत्र तर्हि किं भवति? आभीक्ष्ण्यार्थे तु आभीक्ष्णे नमुल्च इति नित्यं भवति, कारणं तत्र एतद् विकल्पः न भवति। कः विकल्पः? विभाषा अग्रे प्रथमा पूर्वेषु इति विकल्पः न भवति। तत्र उभयमपि भवति। तत्र पूर्वविप्रतिषेधः भवति, अर्थात् आभीक्ष्णे नमुल्च इति नित्यं नमुल् भवति, अथवा क्त्वा भवति, ततः अग्रे पूर्वविप्रतिषेधः। परविप्रतिषेधे परं कार्यं नास्ति, अत्र पूर्वविप्रतिषेधः भवति। कारणं तत्र आभीक्ष्णे नमुल्च इति सूत्रं पूर्वसूत्रमस्ति, 3-4-22 अस्ति। एतत् सूत्रं 3-4-22 अस्ति। किं सूत्रम्? आभीक्ष्णे नमुल्च। 3-4-24 अस्ति विभाषा अग्रे प्रथमपूर्वेषु इति सूत्रम्। वस्तुतः परं सूत्रं विभाषा अग्रे प्रथमपूर्वेषु इति अस्ति, परन्तु अत्र पूर्वविप्रतिषेधः भवति। पूर्वविप्रतिषेधेन तत्र किं भवति? नित्यमेव विधिः भवति। यत्र आभीक्ष्ण्यार्थः भवति इत्युक्ते कश्चन बहुवारं भोजनं कृत्वा व्रजति इत्यर्थः। अग्रे पूर्वमेव बहु भोजनं करोति, तदनन्तरं व्रजति, तर्हि अग्रे भोजं व्रजति इत्यर्थः। पौनःपुन्येन भोजनं, तर्हि अग्रे भोजं व्रजति। तत्र एवं प्रयोगः न भवति। अग्रे भुङ्क्ते व्रजति ततः व्रजति इति प्रयोगः न भवति, कारणं तत्र वैकल्पिकं नास्ति, तत्र नित्यमस्ति नमुल्। अग्रे भोजं व्रजति इति प्रयोगः भवति, अन्यथा अग्रे भुक्त्वा भाषायाः सूक्ष्मप्रयोगाः एते। वयं वस्तुतः तावत् प्रयोगं न कुर्मः इति कृत्वा वयं तस्य भेदं वयम् अवगन्तुं न शक्नुमः। कारणम् अस्माकं दैनिकव्यवहारे तु यदि संस्कृतं व्यवहारः न्यूनः, यदि व्यवह्रियते चेदपि एतादृशसूक्ष्मप्रयोगाणां व्यवहारः तु न भवति इति कृत्वा कदाचित् अस्माकं कृते एतत् सर्वं नवीनं स्यात्। यदि तदेव भाषाभ्यासः नास्ति चेत् व्याकरणशिक्षणं नाम किञ्चित् कठिनमेव भवति सर्वदा। यदि भाषायाः अभ्यासः अस्ति, यदा भुक्त्वा इत्यादिकं वयं जानीमः, अरे एतद् एवं भवति इति, एतादृशसन्दर्भे वयम् एतत् कथं भवति इत्यादिकं भवति। अग्रे भोजं व्रजति, तर्हि भवन्तः अपि वारं वारं भोजनं कृत्वा व्रजतु, तर्हि अवगन्तुं शक्यते कथं भवति इति। अग्रे गच्छामः वयं। कर्मण्याक्रोशे कृञः घमुञ् इति अग्रिमं सूत्रं। खमुञ् प्रत्यय विधायकं सूत्रं। खमुञ् इति प्रत्ययः तत्र कर्मणि उपपदे किं भवति? आक्रोशे अर्थे गम्यमाने
किं भवति धातोः कृञ्ञधातोः धातुविशेषः अस्ति कृञ्ञधातोः तत्र किं भवति खमुञ्ञप्रत्ययः भवति कर्मणि उपपदे आक्रोशे अर्थे गम्यमाने कृञः खमुञ्ञप्रत्ययः स्यात् इति अस्ति खमुञ्ञप्रत्ययः भवति खमुञ्ञप्रत्ययस्य खकारः इत् भवति ञकारः इत् भवति उकारः उच्चारणार्थः भवति अम् इति अवशिष्यते हित् अस्ति इति कृत्वा अरुर्दुषद् अजन्तस्य मुम् इति सूत्रेण मुम आगमः भवति इति वैशिष्ट्यम् अन्यथा नमुल् अनन्तरं खमुञ् इति द्वयोः मध्ये कः भेदः अम् इत्येव अवशिष्यते अनुबन्धलोपोत्तरम् अम् इत्येव भवति तर्हि कः लाभः तर्हि तस्य उत्तरम् एतदस्ति तत्र खमुञ् अस्ति चेत् खित् अस्ति खकारः इत् भवति खित् अस्ति इति कृत्वा अरुर्दुषद् अजन्तस्य मुम् इति सूत्रेण तत्र किं भवति तत्र तत्र मुमागमः भवति यथा एवमस्ति चौरं कारम् आक्रोशति इति अस्ति करोति शब्दः अत्र उच्चारणार्थे अस्ति यदा कस्यचित् गृहे चोरः आगतः चोरं दृष्टवान् सः तर्हि सः आक्रोशं करोति चोरः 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 इति आक्रोशं करोति तर्हि तदेव तत्र विवक्षा अस्ति चौरं कारम् आक्रोशति इति चौरं कारम् आक्रोशति सः चौरं कारम् आक्रोशति इति वदति एतत् श्रुत्वा कश्चन अपरः वदति एकस्य देवदत्तस्य गृहे चोरः आगतः देवदत्तः चोरः चोरः इति कृत्वा आक्रोशं करोति तर्हि देवदत्तः चौरं कारम् आक्रोशति तद्दृष्ट्वा यज्ञदत्तः वदति पश्यतु देवदत्तः चौरं कारम् आक्रोशति इति तस्य भावः चौरं कारम् आक्रोशति इति करोति इति अत्र उच्चारणार्थे अस्ति करोति इति अत्र उच्चारणार्थे अस्ति तदेव करोतिरुच्चारणे चौरशब्दम् उच्चार्य इत्यर्थः चौरं कारम् आक्रोशति इत्युक्ते चौरशब्दम् उच्चार्य आक्रोशति इत्यर्थः अन्यविषयः अत्र अस्ति अत्र चौरशब्दम् उच्चार्य आक्रोशति इति अस्ति तस्मात् तत्र प्रक्रिया एवं भवति समासः अस्ति खलु तत्र चौरम् इति भवति चौरम् इति अस्ति चौरं चौर अलौकिकविग्रहे तु चौर अम् इति भवति प्रधातु खमुञ् प्रत्ययः मूलप्रत्ययः एकवारं प्रत्ययम् अत्र दर्शयामि प्रथमवारम् आगतम् इति कृत्वा खमुञ् प्रत्ययः भवति चौर अम् इति तत्र तिष्ठतु अहं तद् अनन्तरं तेन सह योज्य चौर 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 अम् प्र अम् खमुञ् अम् इति अस्ति तर्हि तत्र अग्रे किं भवति चौर अम् अचोञिणिति इति सूत्रेण तत्र कृ इत्यस्य चौर अम् इति भवन्तः तत्रैव स्थापयन्तु अहम् इतः एव करिष्यामि किञ्चित् वारं वारं तद् लेखने समयः भवति तर्हि अचोञिणिति इति सूत्रेण तत्र किं भवति वृद्धिः भवति कार् कार् अम् इति भवति चौर कार् चौर अम् कार अम् इति भवति अनन्तरं तत्र उपपदसमासः भवति उपपदसमासः भवति चेत् सुबोधातु प्रातिपदिकयोः इति सूत्रेण तत्र अम् प्रत्ययस्य लोपः भवति तर्हि तत्र चौर इति भवति तदनन्तरं
कार इति भवति। कार्यं कारं तर्हि चौर अम् इत्यस्य लोपः चौरकारम् इति भवति। कारमिति खितन्तमस्ति तस्मादेव अरुद्विषदजन्तस्य मुम् इति सूत्रेण तत्र मुम् आगमः भवति। चौर मुम् आगमः भवति चेत् तत्र किं भवति? म इति भवति, कारम् इति भवति। मुमागमः अनुबन्धलोपः, अनुबन्धलोपो भूत्वा चौरं कारम् इति भवति। मकारस्य अनुस्वारः, अनुस्वारस्य परसवर्णः, तर्हि चौरङ्कारम् इति भवति। एवं भवति, चौरङ्कारम् इति भवति। चौरङ्कारम्, चौरङ्कारम् आक्रोशति इति भवति। चौरङ्कारम् आक्रोशति इति प्रयोगः भवति। चौरङ्कारम् आक्रोशति। एतदेव एतस्य सूत्रस्य विवरणमस्ति। चौरङ्कारम् आक्रोशति इति उक्तम्। एवमेव अपरमपि एकं सूत्रमस्ति, स्वादुमि नमुल् इति अग्रिमं सूत्रम्। स्वादुमि नमुल् इति अग्रिमं सूत्रम्। स्वादुमि नमुल् तत्र पश्यामः वयं कर्मण्याक्रोशे अभवत् खमुन्ये, तदनन्तरं स्वादुमि नमुल्। तत्र एवमस्ति, समानकर्तृकयोः पूर्वकाले कृञः इति च अनुवर्तते। स्वादु इति शब्दः अस्ति, स्वादु तस्मिन् अर्थे वर्तमानेभ्यः अन्य स्वादु इति स्वादु शब्दस्य मान्तत्वं निपात्यते अत्र, तदेव स्वादुमि इति अस्ति। स्वादुम शब्दस्य सप्तम्यन्तं रूपमस्ति स्वादुमि इति। स्वादुमि इति स्वादु इति शब्दः, तस्य मान्तत्वं निपात्यते। स्वादु इत्येव अस्ति, परन्तु आचार्यः म योजयित्वा निपातितं रूपं तत्र दर्शयति, स्वादुम इति। स्वादुम इति शब्दस्य सप्तमी एकवचनं स्वादुमि इति अस्ति। स्वादुमि इति प्रयोगस्य कः लाभः इत्युक्ते, तत्र स्वादुमि इति प्रयोगस्य अर्थग्रहणं भवति। अतः स्वादु शब्दस्य प्रयोगे अथवा तदर्थक अन्येषां शब्दानां प्रयोगे च इति तस्य अर्थः भवति। तदेव स्वादुमि इति अस्ति। स्वादुमि इति अर्थग्रहणं करणीयम्। स्वादुमि इति कारणेन स्वादु इति शब्दस्य प्रयोगेऽपि भवति, तदर्थक अन्यशब्दानां प्रयोगेऽपि भवति। एषः नियमः। स्वादु अर्थेषु उपपदेषु कृञः नमुल् प्रत्ययः भवति इत्यर्थः। स्वादु इति वयं जानीमः, तस्य अर्थमपि जानीमः, स्वादु इति। तर्हि स्वादु इति शब्दस्य प्रयोगे पूर्वसूत्रेण तत्र वस्तुतः तत्र किं कर्तुं शक्यमासीत्? नमुल् इति करोति चेदपि तत्र नमुल् इति करोति, खमुञ् इति करोति, भेदः नास्ति, प्रत्ययः तु एकः भवति। तर्हि तत्र किमर्थं न करोति इत्युक्ते, तत्र स्वतः मुमागमं कृत्वा स्वादुङ्कारम् इति कर्तुं शक्यमासीत्, पृथक् प्रत्ययविधानेन कः लाभः इत्यपि प्रश्नः अस्ति। तस्य एक कश्चन विषयः अस्ति। तत्र मूलशब्द स्वादुम् इति कृत्वा यदा स्वादु इत्येव कृत्वा तत्र कमुञ् प्रत्ययं कृत्वा अरुद्विषदजन्तस्य मुम् इति मुमागमं कृत्वा स्वादुं कृत्वा इति रूपं प्राप्नोति स्म। तर्हि पुनः अत्र एतस्य विवरणेन किं भवति इति प्रश्ने सति तत्र स्त्रीलिङ्गशब्दानां तत्र समस्या भवति इति कृत्वा एतस्य विवरणं कृतमस्ति इति कुत्रचित् विवरणे अस्ति। स एकः विषयः अस्ति। कारण स्त्रीलिङ्ग
विग्रहेषु तत्र कार्यं न भवति यदि वयं खमुञ् प्रत्ययं कुर्मः चेत् इति अस्ति। तस्मादेव अत्र एतद् विशेषतया नमुल् प्रत्यय विधानं कृतम् इति अस्ति। तत्र पश्यतु, स्वादु शब्दस्य मान्तत्वं निपात्यते। अस्वाद्यं स्वाद्वीं कृत्वा भुङ्क्ते इत्यर्थे स्वादुं कारं भुङ्क्ते इति। स्वादुं कारम् इति शब्दः पश्यतु, अस्वादीं स्वादीं कृत्वा भुङ्क्ते इत्यर्थे स्वादुं कारम् इति शब्दः। स्वादुं कारम् इति शब्दः अर्थात् स्वादु कृत्वा भुङ्क्ते। तर्हि स्वादुम इति शब्दः अस्ति। स्वादुम इति शब्दः तत्र स्वादुम इति शब्दात् स्वादुम इति शब्दः तत्र दत्तः नमुल् स्वादु अन्य नमुल् इति तत्र अनुबन्धलोपः स्वादुं कार इति स्वादुकार इति भवति। स्वादु शब्दः स्वादुम कारम् इति भवति। तत्र स्वादुम इति निपातितमस्ति। स्वादुम कृ नमुल् अन्य सर्वं यथा पूर्वं। कृ इति भवति चेत् कारम् इति भवति। कृ अं पूर्वं यथा कृतं तदेव अत्र खमुञ् भवतु, खमुञ् भवतु, एवमेवं भवति। तत्र स्वादु इति भवति, स्वादुम इति भवति, कारं भवति, स्वादुं कारम् इति शब्दः भवति। अर्थः एवमस्ति, अस्वादुं स्वादुं कृत्वा भुङ्क्ते इत्यर्थे स्वादुं कारं भुङ्क्ते इति शब्दः। वयम् अत्र तिष्ठामः इदानीं। एतस्य किञ्चित् अग्रे विवरणमस्ति, तद् वयम् अग्रे कुर्मः। सर्वेभ्यः दीपावल्याः शुभकामनाः। शान्तिमन्त्रेण नं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे तत्र पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवाद।